श्री शनिरुवाच। क्रोडं नीलाञ्जनप्रख्यं नीलवर्णसमस्रजं छायामार्ताण्डसम्भूतं नमस्यामि शनैश्चरं। नमोऽर्कपुत्राय शनैश्चराय नीहारवर्णाञ्चितमेचकाय श्रुत्वा रहस्यं भवकामदच्च फलप्रदो मे भवः सूर्यपुत्रः। नमोऽस्तु प्रेतराजाय कृष्णदेहाय वै नमः। शनैश्चराय क्रूराय शुद्धबुद्धिप्रदायिने येर्नामभि स्तौति तस्यातुष्टो भवाम्यहं। मदीयं तु भयं तस्य स्वप्नेऽपि न भविष्यति। इति श्रीभविष्यपुराणे उत्तरपर्वे चतुर्दशोत्तरशततमोऽध्याये श्रीशनैश्चरनामस्तुतिः सम्पूर्णः।